मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्थाय च नमः प्रतरणाय जोतरणाय च नमः तीर्थाय च कुल्याय च नमः जग्याय च पेन्याय च नमः नमः पार्थाय च नमः प्रतरणाय जोतरणाय च नमः तीर्थाय च कुल्याय च नमः जग्याय च पेन्याय च नमः सिकत्याय नमः पार्थाय च